ओं नमो भगवते वासुदेवाय। श्रीकृष्णः कमलानादो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सः कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजातचक्रासी गदासिङ्काम्बुजायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मनः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरा सकटासुरभञ्जनः नन्दव्रजजनानन्दे सच्चिदानन्दविग्रहः नवनीतनव्याप्ताङ्गो नवनीतनटो नमः नवनीतनवाहारे मुचुकुन्दप्रसादः षोडशस्त्रीसहस्रेश स्त्रीभङ्गिर्मधुरकृतिः शुकवागाम्बतर्बिन्दोर्गोविन्दो गोभिदाम्पतिः वत्सवाटचरोनन्तो धेनुकासुरभञ्जनः उत्ताळ्ळत्ताळ्ळभेता चत्तमालश्यामलकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इळापतिक्वरञ्ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासः पारिजातापहारकः गोवर्धनच्चलोद्धात्तगोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुः मधुरानादो द्वारकानायको बली बृन्दावनन्दसञ्चारी तुलसीदामभूषणः समन्तकमणिर्हर्त्रा नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरजाणूरामल्लयुद्धविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्चेत्तद्धुर्योधनकुलान्तकः विदुरक्रूरवरदो भीष्ममुक्तिप्रदायकः जगद्गुरुजगन्नाथो वेणुनाथविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्चेत्तद्धुर्योधनकुलान्तकः भीष्ममुक्तिप्रदायकः जगद्गुरुजगन्नाथो वेणुनाथविशारदः